अथ त्रिलिंग विषये कुल्लिपाक्यभिधे पुरे सोमेश्वर महालिंगात् प्रादुरासीत् स रेणुकः प्रादुर्भूतं तमालोक्य शिवलिंगात् त्रिलिंगजाः विस्मिताः प्राणिनः सर्वे बभूरति तेजसं भस्मोद्धूलित सर्वांगं साररुद्राक्षभूषणं लिंगधारण संयुक्तं लिंगपूजापरायणं जटामुकुट संयुक्तं त्रिपुंड्रांकितमस्तकं कटीतटीपटीभूतकंथापटलबंधुरं दधानं योगदंडंच भस्माधारं कमंडलुं शिवाद्वैतपरिज्ञान परमानंदमोदितं निर्धूत सर्वसंसार वासनादोषपंजरम् शिवागम सुधा सिंधु समुन्मेष सुधाकरं चित्तारविंद संगूढ शिवपादाम्बुजद्वयम् यमादियोगतंत्रज्ञं स्वतंत्रं सर्वकर्मसु समस्त सिद्ध संतान समुदाय शिखामणि वीर सिद्धांत निर्वाह कृतपट्ट निबंधनम् आलोकमात्र निर्भिन्न समस्त प्राणिपातकम् तम पृच्छन् जनाः सर्वे नमन्तः को भवानिति इति पृष्टो महायोगी जनैर्विस्मितमानसैः प्रत्युवाच शिवाद्वैतमहानन्दपरायणः पिनाकिनः पार्श्ववर्ती रेणुकाख्यो गणेश्वरः शिवादेशानुसारेण शिवलिंगादिहाभवं नाम्ना रेणुकसिद्धोऽहम् सिद्धसंताननायकः स्वच्छंदचारी लोकेस्मिन् शिवसिद्धान्तपालकः खंडयन् जैनचार्वाकबौद्धादीनां दुरागमान् इत्युक्ते
भूत्वा पश्यतां तेषां विषयस्थिरचक्षुषां उत्थाय व्योममार्गेण मलयाद्रिमुपागमत्। नवचन्दनकान्तारकन्दलं मन्दमारुतम् अभङ्गुरभुजङ्गस्त्रीसङ्गीतरससङ्कुलम् करिपोतकराकृष्टस्फुरदेलातिवासितम् वराहदंष्ट्रिकाध्वस्तमुस्तासुरभिकन्दरम् पटीरदलपर्यङ्कप्रसुप्तव्याधदम्पतिम् माधवी मल्लिका जातिमञ्जरी रेणुरञ्जितम् तत्र कुत्रचिदाभोग सर्वर्तु कुसुमद्रुमे अपश्यदाश्रमं दिव्यम् अगस्त्यस्य महामुने मन्दारचन्दनप्रायैर्मण्डितं तरुमण्डलैः शाखाशिखरसौलीनतारकागणकोरकैः मुनिकन्याकरानीतकलशाम्बुविवर्धितैः आलवालजलास्वादमोदमानमृगीगणैः हेमारविन्दनिष्यन्दमकरन्दसुगन्धिभिः मरालालापवाचालुवीचिमालामनोहरैः इन्दीवरवरज्योतिरन्धीकृतहरिन्मुखैः लोपामुद्रापदन्यासचरितार्थतटाङ्कितैः हारनीहारकर्पूरहरहासामलोदकैः नित्यनैमित्तिकस्नाननियमार्थैस्तपस्विनाम् प्रकृष्टमणिसोपानैः परिवीतं सरोवरैः विमुक्तसत्त्ववैरस्यं ब्रह्मलोकमिवापरम्। हूयमानाज्य सन्तानधूमगन्धिमहास्थलं शुकसंसत्समारब्ध श्रुतिशास्त्रोपब्रह्मणम् तस्य मध्ये समासीनम् मूले चन्दनभूरुहः सुकुमारदलच्छाया दूरितादित्यतेजसः तडिप्पिङ्गजटाभारैः त्रिपुण्ड्राङ्कितमस्तकैः भस्मोद्धूलितसर्वाङ्गैः स्फुरद्रुद्राक्षभूषणैः नववल्कलवासोभिः नानानियमधारिभिः परिवीतं मुनिगणैः प्रमथैरिव शङ्करम् समुज्ज्वलजटाजालैः
तपः पादपपल्लवैः स्फुरत् सौदामिनी कल्पैः ज्वालाजालैरिवानलम् विशुद्धभस्मकृतया त्रिपुण्डाङ्कितरेखया त्रिस्रोतसेव सम्बद्धशिलाभागम् हिमाचलम् भस्मालङ्कृतसर्वाङ्गम् शशाङ्कमिव भूगतम् वसानं वल्कलं नव्यं बालातपसमप्रभम् वडवाग्निशिखाजालसमालीढमिवार्णवं सर्वासामपि विद्यानां समुदाय निकेतनम् न्यकृतप्राकृताहन्तं निरूढशिवभावनं तृणीकृतजगज्जालं सिद्धीनामुदयस्थलम् मोहान्धकारतपनं मूलबोधमहीरुहम् ददर्श स महायोगी मुनिं कलशसंभवम् तमागतं महासिद्धं समीक्ष्य कलशोद्भवः गणेन्द्रं रेणुकाभिख्यं विवेद ज्ञानचक्षुषा तस्यानुभावं विज्ञाय सहसैव समुत्थितः संप्रणम्य समानीय स्वासने तं न्यवेशयत् लोपामुद्राकरानीतैः उदकैरतिपावनैः पादौ प्रक्षालयामास स तस्य शिवयोगिनः सम्पूज्यतं यथा शास्त्रं तन्नियोगपुरःसरं मुनिर्विनयसम्पन्नो निशसादासनान्तरे समासीनं मुनिवरम् सर्वतेजस्विनां विभुं उवाच शान्तया वाचा रेवणःसिद्धशेखरः निर्विघ्नं वर्तसे किं नु नित्या ते नियमक्रिया अथवागस्त्य तेजस्विन् कुतः स्युस्तेऽन्तरायकाः विन्ध्यो निरुद्धो भवता विश्वोल्लङ्घनविभ्रमः नहुशोरोशलेशोक्ति सद्यः सर्पत्वमागतः आचान्ते भवता पूर्वं पङ्कशेषाः पयोधयः जीर्णास्ते जाठरे वह्नौ दृप्त
तो वातापि दानवः एवं विधानां चित्राणां सर्वलोकातिशायिनां कृत्यानां तु भवान् कर्ता कस्ति गस्त्य समप्रभः शिवाद्वैतपरानन्दप्रकाशनपरायणं भवन्तमेकं शंसन्ति प्रकृत्या सङ्गवर्जितं पुरा हैमवती सूनुः अवदत्ते षडाननः शिवधर्मोत्तरं नाम शास्त्रमीश्वरभाषितम् भक्तिः शैवी महाघोरसंसारभयहारिणी त्वया राजन्मती लोके जातागस्त्य महामुने इति तस्य वच श्रुत्वा सिद्धस्य मुनिपुङ्गवः गम्भीरगुणया वाचा बभाषे भक्तिपूर्वकम् अहमेव मुनीन्द्राणां लालनीयोऽस्मि सर्वदा भवदागमसम्पत्तिः मां विना कस्य सम्भवेत् स्थिरमद्य शिवज्ञानम् स्थिरामि तापसक्रिया भवद्दर्शनपुण्येन स्थिरामि मुनिराजता संसारसर्पदष्टानां मूर्छितानां शरीरिणां कटाक्षस्तव कल्याणं समुज्जीवनभेषजम् समस्तलोकसन्दाहतापत्रयमहानलः त्वत्पदाङ्गुकणास्वादात् उपशाम्यति देहिनाम् रेणुकं त्वां विजानामि गणनाथं शिवप्रियम् अवतीर्णमिमां भूमिं मदनुग्रहकाङ्क्षया भवादृशानां सिद्धानां प्रबोधध्वस्तजन्मनां प्रवृत्तिरीदृशी लोके परानुग्रहकारिणी त्वन्मुखाच्छ्रोतुमिच्छामि सिद्धान्तं श्रुतिसम्मतं सर्वज्ञवदमे साक्षात् शैवं सर्वार्थसाधकम् सद्यः सिद्धिकरं पुंसां सर्वयोगीन्द्रसेवितम् दुराचारैरनाघ्रातं स्वीकृतं वेदवेदिभिः
शिवात्मैक्य महाबोध संप्रदाय प्रवर्तकम्। उक्त्वा भवान् सकल लोक महोपकारम् सिद्धांत संग्रह मनादृत बाह्य तंत्रम् सद्यः कृतार्थयितुमर्हति दिव्य योगिन् नानागम श्रवण वर्जित संशयम् माम्। ओम तत्सत् इति श्री शिव गीतेषु सिद्धांतागमेषु शिवाद्वैत विद्यायां शिवयोगशास्त्रे श्रीरेणुकागस्त्य संवादे वीरशैवधर्मनिर्णये श्रीशिवयोगी शिवाचार्य विरचिते श्रीसिद्धान्तशिखामणौ श्रीरेणुकागस्त्य संभाषण प्रसंगो नाम चतुर्थः परिच्छेदः। ओम तत्सत्।